अथ श्रीलक्ष्मीसहस्रनामस्तोत्रम् ध्यानम् पद्मनाभप्रियाम् देवीं पद्माक्षी पद्मवासिनी पद्मवक्त्राम् पद्महस्ताम् वन्दे पद्मामहर्निशम् पूर्णेन्दुमदनाम् दिव्यरत्नाभरणभूषिता परदाभयहस्ताढ्याम् ध्यायच्चन्द्रसहोदरीम् इच्छारूपाम् भगवतः सच्चिदानन्दरूपिणी सर्वज्ञां सर्वजननी विष्णुवक्षस्थलादया दयालुमनिशन्ध्या यत् सुखसिद्धिस्वरूपिणी हरिः ओ नित्यागतानन्तनित्यानन्दिनीजनर नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी ृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधानादिनी जनमोदिनी नमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी विद्या हंसा वागीश्वरी शिवा देवी च महारात्रिः कालरात्रिस्त्रिलोचना भद्रकाली कराली च महाकाली तिलोत्तमा काली कराल